विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतम् विघ्नम् निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये। दिव्यकारम् सरोजाक्षम् शङ्खचक्रगदाधरम् मुकुन्दद्वारनिलयम् विश्वक्सेनमुपास्महे। मार्कण्डेय उवाच। एवम् युद्धमभूद्घोरम् रौद्रम् दैत्यबलैः सह नृसिंहस्याङ्गसम्भूतैर्नारसिंहैरनेकशः। दैत्यकोट्यो हतास्तत्र केचिद्भीताः पलायिताः। तान् दृष्ट्वातीव सङ्क्रुद्धो हिरण्यकशिपुः स्वयम् भूतपूर्वैरमृत्युर्मगिति ब्रह्मवरोद्धतः। ववर्षशरवर्षेण नारसिंहम् भृशम् बली द्वन्द्वयुद्धमभूदुग्रम् दिव्यम् वर्षसहस्रकम्। दैत्येन्द्रसाहसम् दृष्ट्वा देवा इन्द्रपुरोगमाः श्रेयः कस्य भवेदत्र इति चिन्तापरा भवन्। ततः क्रुद्धो नृसिंहस्तु दैत्येन्द्रप्रहितान्यपि विष्णुचक्रम् महाचक्रम् कालचक्रम् तु वैष्णवम् रौद्रम् पाशुपतम् ब्राह्मम् कौबेरम् कुलिशालिलम् आग्नेयम् वारुणम् सौम्यम् मोहनम् सौरपार्वतम् भार्गवादिबहून्यस्त्राण्यभक्षयतकोपतः। ततः खड्गधरम् दैत्यम् जग्राह नरकेसरी सन्ध्याकाले सभाद्वारे स्वाङ्के निक्षिप्य भैरवः। हिरण्यकशिपोर्वक्षो विदार्यातीव रोषितः उद्धृत्य चान्त्रमाल्यानि नखैर्वज्रसमप्रभैः मेने कृतार्थमात्मानम् सर्वतः पर्यवैक्षत। हर्षिता देवताः सर्वाः पुष्पवृष्टिमवाकिरन् देवदुन्दुभयो नेदुर्विमलाश्च दिशो भवन्। नृसिंहमतितेजस्कम् विदीर्णवदनम् भृशम् लेलिहानम् च गर्जन्तम् कालानलसमप्रभम् अतिरौद्रम् महाकायम् महादंष्ट्रम् महारवम् महावक्त्रम् महारूपम् दृष्ट्वा संक्षुभितम् जगत्। सर्वदेवगणैः सार्धम् तत्रागत्य पितामहः आगन्तुकैर्भूतपूर्वैर्वर्तमानैरनुत्तमैः गुणैर्नाम सहस्रेण तुष्टावश्रुतिसंमितैः। अस्य श्रीलक्ष्मी नृसिंहदिव्यसहस्रनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीलक्ष्मी नृसिंहो देवता श्रौं इति बीजम् श्रीं इति शक्तिः नखदंष्ट्रायुधाय इति कीलकम्। श्रीलक्ष्मी नृसिंह प्रसाद सिद्ध्यर्थे पारायणे विनियोगः। श्रीलक्ष्मी। लक्ष्मीनृसिंहाय अङ्गुष्ठाभ्यां नमः। वज्रनखाय तर्जनीभ्यां नमः। महारौद्राय मध्यमाभ्यां नमः। सर्वतोमुखाय अनामिकाभ्यां नमः। विकटास्याय कनिष्ठिकाभ्यां नमः। वीराय करतलकरपृष्ठाभ्यां नमः। लक्ष्मीनृसिंहाय हृदयाय नमः। वज्रनखाय शिरसे स्वाहा। महारौद्राय शिखायै वौषटे। सर्वतोमुखाय कवचाय हुं। विकटास्याय नेत्रत्रयाय वौषटे। वीर्याय अस्त्राय पटे। भूर्भुवस्वरोम् इति दिग्बन्धः। सत्यज्ञानसुखस्वरूपममलम् क्षीराब्धिमध्ये स्थितम् योगारूढमतिप्रसन्नवदनम् भूषासहस्रोज्ज्वलम् यक्षम् चक्रपिनाकसाभयवराणि बिभ्राणमर्कच्छव्यम् छत्रीभूतफणीन्द्रमिन्दुधवलम् लक्ष्मीनृसिंहम् भजे। लक्ष्मीचारुकुचद्वन्द्व कुङ्कुमाङ्कितवक्षसे नमो नृसिंहनाथाय सर्वमङ्गलमूर्तये। उपास्महे नृसिंहाख्यम् ब्रह्मवेदान्तगोचरम् भूयोल्लासितसंसारच्छेदहेतुम् जगद्गुरुम्। ब्रह्मोवाच ॐ नमो नारसिंहाय वज्रदंष्ट्राय वज्रिणे वज्रदेहाय वज्राय नमो वज्रनखाय च। वासुदेवाय वन्द्याय वरदाय वरात्मने वरदाभयहस्ताय वराय वररूपिणे वरेण्याय वरिष्ठाय श्रीवराय नमो नमः। प्रह्लादवरदायैव प्रत्यक्षवरदाय च परात्पराय पाराय पवित्राय पिनाकिने पावनाय प्रसन्नाय पाशिने पापहारिणे पुरुष्टुताय पुण्याय पुरुहूताय ते नमः। तत्पुरुषाय तथ्याय पुराणपुरुषाय च पुरोधसे पूर्वजाय पुष्कराक्षाय ते नमः। पुष्पहासाय हासाय महाहासाय शार्ङ्गिणे सिंहराजाय सिंहाय जगद्वन्द्याय ते नमः। अट्टहासाय रोषाय ज्वालाहासाय ते नमः। भूतावासाय भासाय श्रीनिवासाय खड्गिने खड्गजिह्वाय खड्गाय खड्गवासाय ते नमः। नमो मूलाधिवासाय धर्मवासाय धर्मिणे धनञ्जयाय धन्याय नमो मृत्युञ्जयाय च। शुभञ्जयाय सूत्राय नमः शत्रुञ्जयाय च। निरञ्जनाय वीराय निर्गुणाय गुणात्मने निष्प्रपञ्चाय निर्वाणप्रदाय निबिडाय च। निरालम्बाय नीलाय निष्कलाय कलात्मने। निमेषाय निबद्धाय निमेषगमनाय च। निर्द्वन्द्वाय निराशाय निश्चयाय निजाय च। निर्मलाय निधानाय निर्मोहाय निराकृते। नमो नित्याय सत्याय सत्कर्म निरताय च। सत्यध्वजाय मुञ्जाय मुञ्जिकेशाय केशिने। हरिकेशाय केशाय कुडाकेशाय वै नमः। सुकेशायोर्ध्वकेशाय केशिसंहारकाय च। जलेशाय स्थलेशाय पद्मेशायोग्ररूपिणे। पुष्पेशाय कुलेशाय केशवाय नमो नमः। सूक्तिकर्णाय सूक्ताय रक्तजिह्वाय रागिणे। दीप्तरूपाय दीप्ताय प्रदीप्ताय प्रलोभिने। प्रसन्नाय प्रबोधाय प्रभवे विभवे नमः। प्रभञ्जनाय पान्थाय प्रभाय प्रतिमाय च। प्रकाशाय प्रतापाय प्रज्वलायोज्ज्वलाय च। ज्वालामालास्वरूपाय ज्वालाजिह्वाय ज्वालिने। महाज्वालाय कालाय कालमूर्तिधराय च। कालान्तकाय कल्पाय कलनाय कलाय च। कालचक्राय चक्राय षट्चक्राय च चक्रिणे। अक्रूराय कृतान्ताय विक्रमाय क्रमाय च। कृत्तिने कृत्तिवासाय कृतज्ञाय कृतात्मने। सङ्क्रमाय च क्रुद्धाय क्रान्तलोकत्रयाय च। अरूपाय सुरूपाय हरये परमात्मने। अजेयायादिदेवाय अक्षयाय क्षयाय च। अघोराय सुघोराय घोरघोरतराय च। नमोऽस्तु घोरवीर्याय लसद्घोराय ते नमः। घोराध्यक्षाय दक्षाय दक्षिणार्हाय शम्भवे। अमोघाय गुणौघाय अनघायाघहारिणे। मेघनादाय नाथाय तुभ्यम् मेघात्मने नमः। मेघवाहनरूपाय मेघश्यामाय मालिने। व्याळयज्ञोपवीताय व्याघ्रदेहाय ते नमः। व्याघ्रपादाय ते व्याघ्रकर्मणे व्यापकाय च। विकटास्याय वीर्याय विश्वरश्रवसे नमः। विकीर्णनखदंष्ट्राय नखदंष्ट्रायुधाय च। विश्वक्सेनाय सेनाय विह्वलाय बलाय च। विरूपाक्षाय वीराय विशेषाक्षाय साक्षिणे। वीतशोकाय वित्ताय विस्तीर्णवदनाय च। विधानाय विधेयाय विजयाय जयाय च। विबुधाय विभावाय नमो विश्वम्भराय च। वीतरागाय विप्राय विटङ्कनयनाय च।